अथैकोनविंशः सर्गः। तस्मिन्नेव ततः काले राजपुत्री त्वनिन्दिता रूपयौवनसम्पन्नम् भूषणोत्तमभूषितम्। ततो दृष्ट्वैव वैदेही रावणम् राक्षसाधिपम् प्रावेपतवरारोहा प्रभाते कदली यथा ऊरुभ्यामुदरम् छाद्य बाहुभ्याम् च पयोधरौ उपविष्टा विशालाक्षी रुदती वरवर्णिनी दशग्रीवस्तु वैदेहीम् रक्षिताम् राक्षसीगणैः ददर्श दीनाम् दुःखार्ताम् नावम् सन्नामिवार्णवे असंवृतायामासीनाम् धरण्याम् संशितव्रताम् छिन्नाम् प्रपतिताम् भूमौ शाखामिव वनस्पतेः मलमण्डनदिग्धाङ्गीम् मण्डनार्हाममण्डनाम् मृणालीपङ्कदिग्धेव विभाति न विभाति च समीपम् राजसिंहस्य रामस्य विदितात्मनः सङ्कल्पहय संयुक्तैर्यान्तीमिव मनोरथैः शुष्यन्तीम् रुदतीमेकाम् ध्यानशोकपरायणाम् दुःखस्यान्तमपश्यन्तीम् रामाम् राममनुव्रताम् चेष्टमानामथाविष्टाम् पन्नगेन्द्रवधूमिव धूप्यमानाम् ग्रहेणेव रोहिणीम् धूमकेतुना वृत्तशीले कुले जातामाचारवति धार्मिके पुनः संस्कारमापन्नाम् जातामिव च दुष्कुले सन्नामिव महाकीर्तिम् श्रद्धामिव विमानिताम् प्रज्ञामिव परीक्षीणामाशाम् प्रतिहतामिव आयतीमिव विध्वस्तामाज्ञाम् प्रतिहतामिव दीप्तामिव दिशम् काले पूजामपहतामिव पौर्णमासीमिव निशाम् तमोग्रस्तेन्दुमण्डलाम् पद्मिनीमिव विध्वस्ताम् हतशूराम् चमूमिव प्रभामिव तमोध्वस्तामुपक्षीणामिवापगाम् वेदीमिव परामृष्टाम् शान्तामग्निशिखामिव उत्कृष्टपर्णकमलाम् वित्रासितविहङ्गमाम् हस्ते हस्तपरामृष्टामाकुलामिव पद्मिनीम् पतिशोकातुराम् शुष्काम् नदीम् विस्रावितामिव परयामृजयाहीनाम् कृष्णपक्षे निशामिव सुकुमारीम् सुजाताङ्गीम् रत्नगर्भगृहोचिताम् तप्यमानामिवोष्णेन मृणालीमचिरोद्धृताम् गृहीतामालिताम् स्तम्भे यूथपेन विना कृताम् निःश्वसन्तीम् सुदुःखार्ताम् गजराजवधूमिव एकया दीर्घया वेण्या शोभमानामयत्ततः नीलया नीरदापाये वनराज्यामहीमिव उपवासेन शोकेन ध्यानेन च भयेन च परीक्षीणाम् कृशान् दीनामल्पाहारान् तपोधनाम् आयाचमानाम् दुःखार्ताम् प्राञ्जलिम् देवतामिव भावेन रघुमुख्यस्य दशग्रीवपराभवम् समीक्षमाणाम् रुदतीमनिन्दिताम् सुपक्ष्मताम् रायत शुक्ललोचनाम् अनुव्रताम् राममतीव मैथिलीम् प्रलोभयामास वधाय रावणः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 19 सर्गः।